श्रीशनिकवचम्। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता सीं शक्तिः सूं कीलिकम्। शनैश्वर प्रीत्यर्थ जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गिग्रस्थितत्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। श्रीशनिकवचम्। अधिध्यानम्। अस्य श्रीशनैश्चरकवचस्य स्तोत्रमन्त्रस्य कश्यपः ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता सीं शक्तिः सूं कीलकम्। शनैश्वर प्रीत्यर्थ जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गिग्रस्थितत्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्वर प्रीतिकरं सर्व सौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो मे यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्व मे कण्ठ भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यम्भ्राता कुक्षिं पात्वस्थितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्यजन्म द्वितीय अस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्ययत्निर्मितं सुरा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति शनिकवचं सम्पूर्णम्। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता सीं शक्तिः सूं कीलकम्। शनैश्वर प्रीत्यर्थ जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गिग्रस्थितत्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्।
कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् श्रीशनिकवचम् अधिध्यानम् अस्य श्रीशनैश्वरकवचस्य स्तोत्रमन्त्रस्य कश्यपः ऋषिः अनुष्टुप् छन्दः शनैश्वरो देवता सीं शक्तिः सूं कीलकम् शनैश्वर प्रीत्यर्थ जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गिग्रस्थितत्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदामं स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरेदिमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्वरप्रीतिकरं सर्व सौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णो मे यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठस्व मे कण्ठ भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यम्राता कुक्षिं पात्वस्थितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पदौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः व्यजन्म द्वितीय अस्थो मृत्युस्थान गतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरे यत् निर्मितं सुरा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः इति शनिकवचं सम्पूर्णम् श्रीशनिकवचम् अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः शनैश्चरो देवता सीं शक्तिः सूं कीलकम् शनैश्वर प्रीत्यर्थ जपे विनियोगः नीलाम्बरो नीलवपुः किरीटी गिग्रस्थितत्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदामं स्याद्वरदः प्रशान्तः शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् श्रीशनिकवचम् अधिध्यानम् अस्य श्रीशनैश्वरकवचस्य स्तोत्रमन्त्रस्य कश्यपः ऋषिः अनुष्टुप् छन्दः शनैश्वरो देवता सीं शक्तिः सूं कीलकम्
शनैश्वर प्रीत्यर्थ जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गिग्रसितत्राशकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरेरेदिमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्वरप्रीतिकरं सर्व सौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो मे यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्व मे कण्ठ भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यम्भ्राता कुक्षिं पात्वस्थितस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्यजन्म द्वितीय अस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरे यत् निर्मितं सुरा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। इति शनिकवचं सम्पूर्णम्। श्रीशनिकवचम्। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता सीं शक्तिः सूं कीलकम्। शनैश्वर प्रीत्यर्थ जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गिग्रस्थितत्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। श्रीशनिकवचम्। अथ ध्यानम्। अस्य श्रीशनैश्चरकवचस्य स्तोत्रमन्त्रस्य कश्यपः ऋषिः अनुष्टुप् छन्दः। शनैश्वरो देवता सीं शक्तिः सूं कीलकम्। शनैश्वर प्रीत्यर्थ जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गिग्रस्थितत्राशकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरेरेदिमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्।
शनैश्वर प्रीतिकरं सर्व सौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो मे यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्व मे कण्ठ भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यम्भ्राता कुक्षिं पात्वस्थिस्तथा। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो जानुयुगं तथा। पदौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्यजन्म द्वितीय अस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरे यत् निर्मितं सुरा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। इति शनिकवचं सम्पूर्णम्। श्रीशनिकवचम्। अस्य श्रीशनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः अनुष्टुप् छन्दः। शनैश्चरो देवता सीं शक्तिः सूं कीलकम्। शनैश्वर प्रीत्यर्थ जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गिग्रस्थितत्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। श्रीशनिकवचम्। अथ ध्यानम्। अस्य श्रीशनैश्चरकवचस्य स्तोत्रमन्त्रस्य कश्यपः ऋषिः अनुष्टुप् छन्दः। शनैश्वरो देवता सीं शक्तिः सूं कीलकम्। शनैश्वर प्रीत्यर्थ जपे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गिग्रस्थितत्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्वर प्रीतिकरं सर्व सौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो मे यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्व मे कण्ठ भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यम्भ्राता कुक्षिं पात्वस्थिस्तथा। नाभिं गृहपतिः पातु
मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो जानुयुगं तथा पदो मन्दगतिः पातु सर्वांग पातु पिप्पलः अंगोपांगानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः व्यजन्म द्वितीय अस्थो मृत्युस्थान गतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरे यत् निर्मितं सुरा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः इति शनिकवचं सम्पूर्णम्।